नमस्ते प्रिय प्रेक्षकाः। अथ भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायः। अत्र साङ्ख्ययोगमिति पदस्य वेदान्ते ज्ञानमार्गः इत्यर्थः एव अवगम्यते। संसारदुःखाभिभूतस्य अर्जुनस्य दयनीयरूपं विवृण्वन् सञ्जयः धृतराष्ट्रं प्रति उक्तैः वाक्यैः द्वितीय अध्यायः आरभते। तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। अथ श्लोकस्य अस्य पदच्छेदः। तं तथा कृपया आविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तम् इदं वाक्यम् उवाच मधुसूदनः। अथ श्लोकस्य अस्य अन्वयः। तथा कृपया आविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तं तं मधुसूदनः इत्थम् उवाच। अतः श्लोकस्य अस्य सारांशः। सञ्जयः इत्थं धृतराष्ट्रं प्रति उवाच। अथ भगवान् कृष्णः कृपायुक्तम् अश्रुपूर्णपर्याकुलं नेत्रयुक्तं व्यसनयुक्तं च अर्जुनम् इत्थम् उवाच। धन्यवादः।